श्री ऋणहर्त्रे गणेशस्तोत्रम्। अथ स्तोत्रम्। सृष्ट्यादौ ब्राह्मणा सम्यक् पूजिता फलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकशिप्वादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथा प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय स्वतपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं ऋणहरस्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यादारुणान्मुक्तः कुबेरा सम्पदं व्रजेत्। फणन्तोऽयं महामन्त्रः सार्थपञ्चदशाक्षरः। ॐ गणेशाऋणिं छिन्दे वरेण्यं हुं नमः फट। इमं मन्त्र पठेदन्ते ततश्च शुचिभावनः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पते समो ज्ञाने धने धनपतिर्भवेत्। अस्यैवायुत संख्याभिः पुरश्चरणमीरितं लक्षमावर्तनात् सम्यक् वाञ्छितं फलमाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। अथ प्रयोगः विनियोगः। अस्य श्रीऋणहर्त्रे गणेशपते स्तोत्रमहामन्त्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीऋणहर्त्रे गणपतिर्देवता ग्लौं बीजं गः शक्तिः गं कीलकं मम सकलऋणनाशने पाठे विनियोगः करन्यासः। ॐ गणेशङ्गुष्ठाभ्यां नमः। ॐ ऋणं छिन्दे तर्जनीभ्यां नमः। ॐ वरेण्यं मध्यमाभ्यां नमः। ॐ हुं अनामिकाभ्यां नमः। ॐ नमः कनिष्ठिकाभ्यां नमः। ॐ फट् करतलकरपृष्ठाभ्यां नमः। षडङ्गन्यासः। ॐ गणेशहृदयाय नमः। ॐ ऋणं छिन्दे शिरसे स्वाहा। ॐ वरेण्यं शिखायै वसुधा। ॐ हुं कवचाय हुं। ॐ नमः नेत्रत्रयाय वौषट। ॐ फट् अस्त्राय फट। ध्यानम् सिन्दूरवर्णं
द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम् लमित्यादि पंचपूजा मंत्रः ओम गणेश ऋणं छिन्दे वरेण्यं हुं नमः फट इति श्री ऋणहर्त्री गणेश स्तोत्रम् संपूर्णम्।